नारायण स्वामीजी। नारायण नारायण। तत्र सर्वादौ भवति उद्योग अवभासनं चर्या, उद्योग अवभासनं चर्वणम् अलङ्ग्रासः। अलङ्ग्रासः जी विभागः वा। तो अत्र ग्रास ग्रास तृप्ति तथात्र कम कम नाम आनन्दं भवति, ग्रासः तृप्तिश्च। ग्रास जी इत्यत्र अलङ्ग्रास इति अस्य अभिप्रायेण। तदभावात् न विस्फारः, विस्फारः सङ्कोचवर्जिते तस्मिन् तदभावात् विस्फारः रोधः न भवति। ग्रासतित्रि तथात्रकं ग्रास ग्रासः तदनन्तरम् अलङ्ग्रासानन्तरं तृप्तिर्भवति, तदैव आनन्दं। किन्तु उक्तनीत्या संरोधस्फारग्रासादि भासते, न तथा भासनात् चान्यवस्तु विश्वत्र किंचन इत्यलं खेचरी चक्र गोष्ठ्यालापेन भूयसा को वाभिनवगुप्तेऽस्मिन् योगः संवेदने संवेदनक्रमे। जी तो अलङ्ग्रास इत्यादि तद्भवति, किन्तु उक्तनीत्या संरोधस्फारग्रासादि भासते। सर्वादौ संरोधः संरोधः रश्मिचक्रस्य, जी तदनन्तरं स्फारः ग्रासः इत्यादीनां क्रमः। न तथा भासनात् चान्यवस्तु विश्वत्र किञ्चन, एवं भासनेन अन्यत् विश्वे किमपि तद्व्यतिरिक्तं किमपि नावशिष्यते, न च प्रति अनुभूयते इत्येव निरोधः। अत्र निरोधः प्रसरव्याघातः निरोधः न भवति जी इति अलं खेचरी चक्रगोष्ठ्यालापयेन भूयसा। तत्र खेचरी चक्रगोष्ठ्यां यत् बहु आलापः भवति तत् अलं तेन को वाभिनवगुप्ते अस्मिन् योगः संवेदने क्रमे। तो अस्मिन् योगेन संवेदनक्रमे योगेन योगः ज्ञातव्यः इति तत्र लिखितं शास्त्रेषु। जी यदस्माभिः पाठादिकं क्रियते, यद्वा यत् योगसूत्राणां पारायणं क्रियते, तत्तु केवलम् अस्य दिग्मात्रं भवति। जी वस्तुतः यद् भवति तत् किम्? स्वानुभूत्यैकगम्यत्वात् विषयस्य। तत्र जी स्वयम् अभिनवगुप्तः अस्य ग्रन्थस्य प्रणेता कथयति, को वा अस्मिन् योगः संवेदनक्रमे अभिनवगुप्तेऽस्मिन् योगः संवेदने क्रमे को वा इति ये आत्मनः तत्र लाघवं ज्ञापयति। यद्वा अभिनवगुप्तेऽस्मिन् योगः संवेदनक्रमे अभिनवगुप्ते नाम अत्र गोपनीयत्वात्। जी नूतने गोपनीये वा योगे संवेदनक्रमे कः समर्थः इत्यस्य पर्याय इत्यस्य अर्थः। प्रकृतं ब्रूमहे देवी विशिष्टाश्चित्र संविदः, यावत् तावत् तदूर्ध्वोर्ध्वं स्रोतो यद् भेदवर्जितम्। तो इदानीं यः प्रसङ्गः प्रचलति, देवी विशिष्टाः यत् चित्र संविदाः देव्याः यत् विशिष्टं यत् चित्रं वैचित्र्यं चित्रीकृतं संविदा, यत् तावत् तदूर्ध्वोर्ध्वं स्रोतो यद् भेदवर्जितं, यत् तस् ऊर्ध्व अधः वाम दक्ष इत्यादि पंचस्रोतानां उल्लेखः आगतः तन्त्रसारादिग्रन्थे। जी स्रोतः नाम आगमस्य परंपरा, यतः परमेश्वरस्य पंचमुखेभ्यः पंचविधः आम्नायः विनिसृतः। जी सौरभर्गशिखादीनि ततः शास्त्राणि तेनिरे, उक्तं भर्गशिखायां च देवेन परमेष्ठिना देवेन भर्गशिखा नामक तंत्रशास्त्रे एवं प्रोक्तं सौरभर्गशिखादीनि ततः शास्त्राणि तेनिरे। ततः नाम तस्मात् कारणात्, न तस्मात् जी पंचस्रोतः इत्यस्मात्। उक्तं भर्गशिखायां च देवेन परमेशिना ऊर्ध्वस्रोतोद्भवं ज्ञानं तत्परमं प्रियं तत् परमं प्रिये परमध्वनिना ऊर्ध्वं संविदरूपाभिधायिना ईशान वक्तृनिर्याता तत्सिद्धान्ताद् भेद कस्मात् मुखात् कः आगमः विनिसृतः इत्यस्य अत्र विवेचनं भवति। ऊर्ध्वस्रोतोद्भवं ज्ञानम् इदं तत्परमं प्रिये।
ऊर्ध्वश्रोत ऊर्ध्वमुख पंचमुखस्य ऊर्ध्वमुखः प्रायशः ईशानवक्त्रम् एव ऊर्ध्ववक्त्रं मन्यते। जी कथम्? जी ऊर्ध्वस्रोतोद्भवं ज्ञानमिदं तत्परमं प्रिये परमध्वनिना ऊर्ध्वं समिद्रूपाभिधायिना। ऊर्ध्वं वक्त्रम् ऊर्ध्वस्रोतं वा भवति संविद्रूपम्। जी ईशानवक्त्र निर्यातात् सिद्धान्तात् भेदमादिशत् अत्रापि पूर्वभेदांश व्यामिश्री भावचित्रिताः। अद्य दक्षिणीय महाभागा न आगता। ईशानवक्त्र निर्यातात् सिद्धान्तात् भेदमादिशत्। सिद्धान्तात् ईशानवक्त्र यत् ईशानवक्त्रात् ऊर्ध्ववक्त्रात् यत् निर्गतः तस्मात् किंचित् भेदः अस्य संभाव्यते। अत्रापि पूर्वभेदांश व्यामिश्री भावचित्रिताः। तत्र पूर्वात् पूर्ववक्त्रात् किंचित् भेदः अस्य मिश्री भावः चित्रितः। विज्ञान संपदस्तांस्तन्वते शास्त्र विभ्रमान् इह यावत्तु मुख्येयं षडात्मा शास्त्र संततिः। एतावता ऊर्ध्ववक्त्रात् किंचित् भेदे सति अपि यत् षडात्मा शास्त्र संतति षड्विधा शास्त्र संततिः विज्ञान संपदस्तांस्तन्वते शास्त्र विभ्रमान्। विज्ञान संपदः तान् शास्त्र विभ्रमः नाम सिद्धांत व्यतिरिक्तेषु विभ्रम बुद्धिः अत्र निधीयते। एतत् पूर्वार्धभागीनि त्रिकशास्त्राणि यानि तु षडर्थ संज्ञया तानि गुरुभिर्भाषितान्यलम्। तो एतत् पूर्वार्धभागानि यानि त्रिकशास्त्राणि षडर्थ संज्ञया तानि गुरुभिर्भाषितान्यलम्। तो तासां नाम भवति षडर्थशास्त्रम्। षडर्थः भवति त्रिकम् एव, त्रिः। षट् संख्याया अर्धं त्रिः भवति। तो षडर्थः नाम त्रिकसंज्ञया तानि गुरुभिर्भाषितान्यलम् न तु गूढरहस्यत्वादेव एष वचनक्रमः एवं हि द्वादशार्धार्धम् इत्याद्यपि न किं भवेत्। ये षडर्थ संज्ञाया भवति सा षडर्थ संज्ञा गूढरहस्यत्वादेव षडर्थ संख्या भवति। त्रिकशास्त्रस्य यत् षडर्थ संख्या भवति अस्मिन् कश्चित् आशयः निगूढाशयः भवति। आशयः गूढः भवति अभिप्रायः न तु गूढरहस्यत्वादेव एष वचनक्रमः एवं हि द्वादशार्धार्धम् इत्याद्यपि किं न भवेत्। इदानीं वादिनः पृच्छ्यते द्वादशार्धम् अपि स्यात्, द्वादश नित्यस्य अर्धस्य अर्धमपि त्रिकं भवति, तत् कथं न भवति। अस्माकं क्रमे द्वादशार्धा नाम काचित् देवी अपि भवति, द्वादशार्धा देवी। अत्र शक्तित्रयं मुख्यं संपूर्ण स्थिति कल्पते अनन्योन्योपरोधेन पूर्णं पूर्णचिदात्मकं ततः परं तु तृतीयं कस्याश्चिद् गुणताजुषी अन्यस्यां गुणताभाजी यामलं परिभाष्यते। तो अन्योपरोधेन पूर्णं चिदा अथ शक्तित्रयं मुख्यं संपूर्ण स्थिति कल्पते। अत्र नाम अस्मिन् षडर्धशासने शक्तित्रयं मुख्यं ज्ञानच्छाक्रिया इत्यादि मुख्यं संपूर्ण स्थिति कल्प्यते अन्योन्योपरोधेन। यत् कदाचित् अन्योन्य कस्यचित् शक्तिरतिरेकेन अन्यासां पराभवः, अन्यासां न्यगभावेन अन्यासां उद्भवः एवं पूर्णं पूर्णचिदात्मकम् अत्र परिभाष्यते, कल्पते संपूर्ण स्थिति कल्पते। परं ततः परं तु तृतीयं कस्याश्चित् गुणताजुषी अन्यस्यां गुणताभाजी यामलं परिभाष्यते। ततः परं तु तृतीयं कस्याश्चित् गुणताजुषी अन्यस्यां गुणताभाजी यामलं परिभाष्यते। पूर्णचिदात्मके तृतीयस्य अन्यस्यां गुणताभाजी यामलं परिभाष्यते। अन्योन्यस्य पश्चात् विशिष्टेरर्थोगैः तद्वैचित्र्योपाधियोगतः पृथग्भाववियोगासु स्वात्मशक्तिषु पंचषु चित्स्पन्देच्छाविदा कर्म रूपासु सौचितीवशात् पंचब्रह्मांग सुभगात् स्फुरद भावांशबोधजम्।
तो ये कि पर ततः परम तृतयम कस्याश्चित गुणताजुषी पूर्णचिदात्मके अन्योन्योपरोधेन पूर्णं पूर्णचिदात्मकम पूर्ण स्थिति कल्प्यते। ततः परम विसर्ग प्रक्रियायां पूर्णचिदात्मकात् यदानीं पूर्णचिदात्मके यदानीं विसर्गः सृष्टोन्मेषः जायते ततः परं तृतीयं कस्याश्चित् गुणताजुषि अन्यस्यां गुणताभाजी यामलं परिभाष्यते। तदनन्तरं ये गुणेषु अन्यस्यां गुणताभाजी तत्र तदानीम् एतेषां गुणत्वं भवति परमेश्वरे साम्यावस्थायां पूर्णचिदात्मके। तदनन्तरं गुणः गुणी इत्यादि विभागेन अन्यस्यां परमेश्वर व्यतिरिक्तानां गुणताभाजी यामलं परिभाष्यते। तदनन्तरं भवति पश्चात् विशिष्टेरर्थौघैः तदनन्तरम् अर्थस्य सृष्टिर्भवति। तदवैचित्र्योपाधियोगतः पृथक् भाववियोगास्तु स्वात्मशक्तिषु पंचसु स्वात्मशक्तिषु ज्ञानेच्छा क्रिया चित्परा चिद आनंद इत्यादिषु पृथक् भाववियोगासु चित्स्पंदेच्छा विदकर्मासु चित्तशक्ति स्पंद इच्छा ज्ञान कर्म रूपासु स्व औचितीवशात् पंच ब्रह्मांग सुभगात् स्फुरत भावांश बोधजम्। पंच ब्रह्मा एतेषां पंचशक्त्यादीनाम् अनुरूपात् पंचशक्तिषु पृथक् भाव वियोगासु सौचितीवशात् पंच ब्रह्म एतेषां पंच ब्रह्म पंचकं भवति। तत्पुरुषे ईशान वामदेव सद्युजात अघोर यद्वा पंच ब्रह्मांग सुभगात् स्फुरद भावांश बोधजम् रूपम शास्त्रात्मतां प्राप्तं पंचधैव विरज्यते। एतावता अनुत्तरस्य ईशानवक्त्रात् समुद्भूतस्य यद्वा अनुत्तरवक्त्रात् सम्भूतस्य अस्य त्रिक इत्यादि क्रमस्य त्रिकशास्त्रस्य एव औचित्यं त्रिकशास्त्रस्य एव सर्वोपरि सर्वाधिकत्वं साधितम्। अन्येषां तु गुणत्रयाणाम् अन्योन्य संयोगात् यद्वा तद्वैचित्र्योपाधियोगात् स्वात्मशक्तिषु चित्स्पंदेन इच्छा ज्ञान इत्यादि सौचितीवशात् पंच ब्रह्मांग सुभगात् स्फुरद भावांश बोधजम्। तत्र केवलम् अंशमात्रं तस्य बोधः अन्यत्र पंचाम्नायेषु भवति। रूपं शास्त्रात्मतां प्राप्तं पंचदैव विजृम्भन्ते तथा हि प्रागनन्तान्त स्थितिभावौघजृम्भणम् यावत् करोति भगवान् तावदीश मुखस्थितिः यावत् तथा हि स्वगृहात् क्वापि यासो प्रथमक्षणे ये को आसीत् रूपं शास्त्रात्मतां प्राप्तं पंचदैव विजृम्भते। अस्यापि शास्त्रत्वं भवत्येव अवशिष्टानां पंचाम्नायात् विस्मृतानां शास्त्राणां। तथा हि प्रागनन्तान्त स्थितभावौघजृम्भणम् यतो हि पूर्वं सर्वेपि एतेषाम् अनन्तौघ भावौघ जृम्भणम् अनन्तात् पूर्वं भवति। प्राग अनन्तान्त स्थित भावौघ जृम्भणम् अनन्ते अभ्यन्तरे अनन्तस्य अभ्यन्तरे या स्थितिः तस्मिन् ये भावानां समूहः तस्य यत् पंचविधः जृम्भणं भवति यावत् भवान् करोति भगवान् तावत् ईशमुखस्थितिः तावत् ईशानवक्त्रे स्थितिर्भवति। कि बहुतां पुरतां मालिनी विजया नास्ति किं दिवाकर जी? मालिनी विजयः ग्रन्थे स्थाप्यताम्। अपरा अस्य कृते अपरः अपि मोबाइल अपेक्षते। जी जी एकस्मिन् ये PDF इति अवलोक्यताम् अपरे जी दीयताम्। अन्तस्थाया भिन्नाया क्रियाशक्तिर्विजृम्भणे क्रमाद् उन्मिषते तावान् एष स्फारः प्रतायते
क्रियाशक्तेः स्फुटस्फारः मायात्वं प्रतिपद्यते। यावत् भगवान् करोति तावत् ईशानमुखे ऊर्ध्ववक्त्रे अस्य स्थितिर्भवति। जी जी अन्तस्थायाः अभिन्नायाः क्रियाशक्तिर्विजृम्भणे। अन्तस्था नाम अनन्तस्य अभ्यन्तरे स्थितायाः, जी अभिन्नाया अनन्तात् अविनाभावापन्नायाः क्रियाशक्तेः विजृम्भणे क्रमाद् उन्विषते तावान् एष स्फारः प्रतायते। अग्रे यः स्फारः भवति क्रमाद् जी उन्विषते, ये पंचब्रह्म इत्यस्य अग्रे क्रमाद् उन्मिषते तावान् एष स्फारः प्रतायते। क्रियाशक्तेः स्फुटस्फारः मायात्वं प्रतिपद्यते। क्रियाशक्तेः यः स्फुटः स्फारः भवति तत् भवति मायातत्त्वम्। जी मायातत्त्वस्वरूपे हि शिवेशानी इति वक्ष्यते। शुद्धाशुद्धेतराशुद्ध विश्वनिर्माणकारिणः। मायातत्त्वस्वरूपे एतत् पञ्चब्रह्म इति केषाञ्चित् मते शुद्धविद्यामारभ्य शिवपर्यन्तानां पञ्चशुद्धाध्वानां पञ्चब्रह्म इति संज्ञा भवति। जी तदनन्तरं मायातत्त्वस्वरूपे हि शिवेशानी इति वक्ष्यते। शुद्धाशुद्धेतराशुद्ध विश्वनिर्माणकारिण। ये शुद्ध अशुद्ध, शुद्धेतरः शुद्धः, शुद्धाशुद्ध इति पूर्वम् अस्य विवेचनं जातम्। जी तदनन्तरं क्रियाशक्तेः यत् स्फुटं स्फारः तस्य नाम मायातत्त्वम्। मायातत्त्वं प्रतिपद्यते प्रतिपत्स्ये इति पाठः। प्रतिपत्स्ये इति आत्मनेपदं भवति किम्? प्रतिपत्स्यते, भविष्यद्वृत्त्या प्रतिपत्स्यते। प्रतिपद्यते मायातत्त्वस्वरूपे हि शिवेशानी इति कथ्यते। मायातत्त्वपर्यन्तं भवति। मायातत्त्वस्वरूपे हि शिवेशानी इति शिवः ईशानी वक्ष्यते। शुद्धेतराशुद्ध विश्वनिर्माणकारिणः। पंचमत् मंत्रतनोः शंभोर्निर्मेया शुद्ध संगतिः अस्त्येव पूर्वकोट्यां हि सर्वमेव व्यवस्थितम्। तथापि स्वगृहात् क्वापि यासो प्रथमक्षणे यावत् किंचन कर्तव्यं तच्च मध्यवृत्तितो तुटिपातेति सर्वज्ञ। तथापि स्वगृहात् क्वापि यासो प्रथमक्षणे यावत् किंचन कर्तव्यं तच्च मध्यवृत्तिः यच्च मध्यवृत्तितो तुटिपातेति सर्वज्ञ सर्वकर्तृत्वलब्धता ततएव विशेषांश निष्कंपक कुशलात्मनाम्। ये पंच मंत्रतनोः शंभोर्निर्मेया शुद्ध संगतिः अस्त्येव पूर्वकोट्यां हि सर्वमेव व्यवस्थितिम्। पंचमंत्रतनोः शंभो पंचमंत्राः भवति। इतः विज्ञानाकल प्रलयाकल मंत्र मंत्र महेश्वर पंचमंत्रतनुः शंभोर निर्मेया शुद्ध संगति। तस्य अशुद्ध संगति निर्मेया यद्वा निर्मेया शुद्ध संगति अस्त्येव पूर्वकोट्यां हि सर्गोन्मेषात् पूर्वकोट्यां सर्वमेव व्यवस्थितिं। सर्वे समत्वेन शुद्धाशुद्ध शुद्ध शुद्धेतर शुद्ध अशुद्ध तिसृणां तत्र व्यवस्थितिः पूर्वमेव। तथा हि स्वगृहात् क्वापि यासो प्रथमक्षणे यावत् किंचन कर्तव्यं यच्च तन्मध्यवृत्तितो तुटिपातेति सर्वज्ञ सर्वकर्तृत्व संज्ञा तथैव विशेषांश निष्कंपक कुशलात्मनः। तस्य पूर्वकोट्यां सम्यक् सर्वमेव व्यवस्थितं कथं भवति? तथा स्वगृहात् क्वापि यासोः प्रथमक्षणे स्वगृहात् यदि क्वचित् गन्तुम् इच्छति यासोः तस्य गमनात् पूर्वं तस्य गमनक्रिया न भवति, गृहे स्थितिरेव भवति। भवति न वा? जी अतएव सर्वमेव पूर्वकोट्यां सर्वमेव व्यवस्थितिं सर्वेषां समत्वेन व्यवस्थितिः भवति। सर्वमेव व्यवस्थितं सर्वं तत्र व्यवस्थितं। कथं व्यवस्थितं? यथा हि स्वगृहात् क्वापि यासोः
प्रथमक्षणे यावत् किञ्चन कर्तव्यं तत् किमपि कापि क्रिया न भवति, ययासा मात्रं भवति, गमनक्रिया तावत् न भवति। किन्तु जी सा गमनक्रिया ययासा गन्तुम् इच्छायां व्यवस्थिता विद्यते। तुटिपातेति सर्वज्ञ सर्वकर्तृत्वलब्धता, तत् सूत्रमपि वर्तते, तुटिपाते सर्वज्ञत्व सर्वकर्तृत्वलाभः। तत एव विशेषांश निष्कंपक कुशलात्मनां तथा ही जात्य खड़गाग्र धारा संस्पर्श संमिता स्फुरत्व समकालम धीर विशेषांशान प्रकर्षति। रत्न तत्व स्फुट प्रज्ञो विद्युत काल दर्शितान तास्तान विशेषांश्चिनुते रत्नानां भूयसामपि अनेक ये तथा ही तुटिपातेन यत् सर्वज्ञ सर्वकर्तृत्व लब्धता प्राप्तिर्भवति तत एव विशेषांश निष्कंप कुशलात्मनां ततः विशेषांशे निष्कंपः विशेषांशे तस्य पूर्ववृत्ते पूर्वकोटौ यत् विशेषांशः भवति तत्र निष्कंप कुशलात्मनां तत्र निष्कंप विषये ये निश्चिताः सन्ति कुशलाः सन्ति तथा ही जात्य खड्गाग्र धारा संस्पर्श संमिता स्फुरत्व समकालम धीर विशेषांशान प्रकर्षति। रत्न तत्व स्फुट तथा ही जात्य खड्गाग्र धारा संस्पर्श संमिता। खड्गधारायाः अग्रे संस्पर्श संमिता संस्पर्श सदृशं यत् समकालं स्फुरत्वं भवति धीः विशेषांशान् बुद्धेः विशेषांशान् तत्र प्रकर्षति इत्येव अस्य अर्थः भवति। अस्य तथा हि यत्र द्वितीयं प्रकरणं भवति तथा हि जात्य खड्गाग्र धारा संस्पर्श संमिताः खड्गादीनाम् अग्रधारायाः संस्पर्श सदृशं स्फुरत्व समकालं यत् धीर्भवति तत् विशेषांशं प्रकर्षति। विशेषांश प्रकर्षः भवति अत्यंत सूक्ष्मया बुद्ध्या तस्य सृष्टेः यद्वा पूर्वकोटौ यत् सर्वमेव सम्यक्तया यत् व्यवस्थितं यत् भवति तत् कथं भवति अतीव तीक्ष्णया बुद्ध्या तत् बोधगम्यः भवति। रत्न तत्व स्फुट प्रज्ञो विद्युत तत्कालदर्शितान् तास्तान् विशेषांश्चिनुते रत्नानां भूयसामपि। रत्न तत्वे यस्य प्रज्ञा स्फुटं भवति तत्तद् विद्युत तत्कालदर्शितान् यत् विद्युत धारा यथा एकस्मिन् एव विद्युत तडेत् इत्यस्य एकस्मिन् एव निमेषे सर्वं दृश्यते तास्तान् विशेषांश्चिनुते रत्नानां भूयसामपि। अनेक स्वर संभार स्पर्शलाघव युजिते वीणायाम एक विस्तारी वैचित्र्यं वेत्ति तन्मय। नित्येन त्रुटिपातेन कीदृशं सर्वज्ञत्वं सर्वकर्तृत्वं भवति इति अग्रे वदति। निबिडाभ्यासधाराग्र विश्रांत श्रवणेन्द्रियः वेत्येव तत्स्वरां शान्तः श्रुत्यूनाधिकतामपि। आस्ताम् अभेदवादेऽस्मिन् अयत्नेनैव सिद्ध्यति एतद् यत्र विभातेति भेदे वास्तवमद्वयम् भेदैक जीविते शास्त्रे यावदेतत् स्थितं स्फुटं तथा हि पतंजलिना पादे वैभूतनाम्नि। ये भेदैक जीविते शास्त्रे आस्ताम् अभेदवातेऽस्मिन् अयत्नेनैव सिद्ध्यति एवं एतद् यत्र विभात्यपि भेदे वास्तवमद्वयम्। निबिडाभ्यास धाराग्र विश्रांत श्रवणेन्द्रियः वेत्येव तत्स्वरान् शान्तान् श्रुति ऊनादिकामपि तत्सर्वम् असौ एव त्रुटिपातेन सर्वज्ञत्व सर्वकर्तृत्वलाभेन तत्सर्वं जानाति। आस्ताम् अभेदवादेऽस्मिन् अयत्नेनैव सिद्ध्यति एतद् यत्र विभातेऽपि भेदे वास्तवमद्वयम् भेदैकजीविते शास्त्रे यावदेतत् स्थितं स्फुटं तथा हि पतंजलिना पादे वैभूतनाम्। तो अभेदवादे एवं वरम स्यात् किंतु एतद् यत्र विभाते भेदेऽपि वास्तवमद्वयम्।
एतद् यत्र विभातीपि भेदे वास्तवमद्वयं भेदैकजीविते शास्त्रे यावदेतत् स्थितं स्फुटम्। अभेदशास्त्रेपि एवं भवति, भेदैकजीविते येषां शास्त्राणां भेदाः उपजीव्यं तत्रापि एतत् स्फुटतया प्रतीयते। तथा हि पतञ्जलिना पादे विभूतिपादे पतञ्जलिना किं निरूपितं न्यरूप्यत प्रातिभाद्वा सर्वमत्र मयापि च प्रातिभे प्रथमोन्मेषे संविदरूपिणि अखण्डिते स्थितः सर्वस्फुरत्तात्मा एवं जगति निर्मीये निर्मित सा स्वीकृतं बलात्। तत्प्रातिभं ज्ञानं प्रातिभात ज्ञानात् प्रातिभे प्रथमोन्मेषे संविदरूपिण्यखण्डिते। अखण्डे संविदि प्रथमोन्मेषः यत् भवति तद्भवति प्रातिभं। तस्मिन् प्रातिभे ज्ञाने सर्वं स्फुरत्तात्मकं। यद्वा यत् किञ्चित् अग्रे यस्य स्फुरणं भविष्यति तत् सर्वं तस्मिन् स्थितं भवति। सर्वसिद्धिफलोदयः एवं जगति निर्मेये निर्मितसा स्वीकृतं बलात् अशुद्धम् अपि तद्रूप नानावैचित्र्य योग्यपि सामान्याकाररूपेण दलं भेदात्मसुन्दरम्। आस्ते प्रोन्मिषितं सैषा भेदात्मिका स्थिति अतएव एव हि सादाख्ये ज्ञानशक्ति स्वरूपिणी अशुद्ध लेशकालुष्यात् परापर तया स्थितिः। तेनेश भुक्ताद् एतस्माद् अपि ऊर्ध्वपदभागिनः माया प्रकटनौत्सुक्याद् तत्संस्कार जुषस्तथा बहुक्रिया समारंभमयं विविधमन्त्रणं प्रादरभूतमहाज्ञान संततिश्च शिवप्रदं सहि तत्रापरो भावः परभावनिमीलितः। एतावता प्रातिभेऽपि ज्ञाने प्रातिभस्य ज्ञानस्य पूर्वं यदानीं प्रातिभं ज्ञानं भवति तत्र प्रातिभे प्रथमोन्मेषे प्रातिभस्य ज्ञानस्य यावत् प्रथमोन्मेषः भवति तावत् अखण्डे संविदरूपिणी स्फुरत्तात्मता स्थितः। अस्य ये संगतिः सम्यक् लगति न वा? प्रकरणः किं चलति? जी समझे। ये सर्वज्ञ सर्वकर्तृत्व किं तुटिपाते आदौ तुटिपातः किं भवति? तुटिपातः तत्र विश्वस्य उन्मेषे जी प्राग अनंतांत स्थित भावौ गजृंभणम् अनन्तस्य अन्ते स्थितं यत्किमपि भावः वर्तते तस्य जृंभणं भगवान् यावत् करोति तो तत् अन्तस्थाया अभिन्नायाः क्रियाशक्तिर्विजृंभणेन तत् क्रमाद् उन्मिषे तावन्नेष स्फारः प्रतायते। ये स्फारः सशिक्षोन्मेषात् पूर्वं यद्भवति तत् प्रातिभं ज्ञानं यावत् उत्पद्यते प्रातिभज्ञानस्य उत्पत्तेः पूर्वं किंचित तस्य पूर्वमेव ईदृशम् अस्य बोधः भवति। जी सर्वज्ञत्व सर्वकर्तृत्व इत्यादि लाभः। जी एवं जगति निर्मेये निर्मित सा स्वीकृतं बलात्। निर्मेये जगति निर्मित सा वा निर्मातुम् इच्छा बलात् स्वीकृता। यदा पुरा उदाहरणं दत्तं गृहात् यासोः किञ्चित् कर्म न भवति, किञ्चित् तस्य कर्तृत्वं न भवति। यासोः तद् गमनक्रिया इदानीं न अभूत्, किन्तु जिगमिषा भवति। यासोः गन्तुम् इच्छायाः तत्र समावेशः भवति। जी एवमेव इहापि जगति निर्मेये निर्मित्सा स्वीकृतं बलात्। निर्मेये जगति निर्मित्सा निर्मातुम् इच्छा स्वीकृतम्। अशुद्धमपि तद्रूप नानावैचित्र्य योग्यपि सामान्याकाररूपेण दलं भेदात्मसुन्दरम्
रूपेण दलं भेदात्म सुंदरम। अच्छा, आस्ते प्रोन्मिषितां सैषा। आस्ते प्रोन्मिषितां शेषा भेदा भेदात्मिका स्थितिः, अतएव हि सादाख्य ज्ञान शक्ति स्वरूपिणी अशुद्ध लेश कालुष्यात् परात् परतर परात् परापरतया स्थितिः तेनेश भुक्ताः भुक्ताद् एतस्माद् अपि ऊर्ध्वपदभागिनः माया प्रकटनौत्सुक्यात् तत्संस्कार जुषस्तथा बहुक्रिया समारंभमयं विविधमन्त्रणम् प्रादुर्भूतं महाज्ञान संततेश शिवप्रदम सहि तत्रापरो भावः परभाव निमीलितः न तु रूढिमुपागच्छेत् अशुद्धाध्वविधाविव तेन वैष्णव बौद्धादि शासनांतर निष्ठिता यथा सम्यग् न मुच्यन्ते न तथा यथा सम्यग् न मुच्यन्ते न तथा शैव संस्कृताः अतिमार्गक्रमकुलत्रिगस्रोतान्तरादिषु। तो एतेषां मते माया प्रकटन औत्सुक्यात् संस्कार जुषः यद्भवति बहुक्रिया समारंभमयं यत् अनेकविधं मन्त्रणं भवति तत् प्रादुर्भूत महाज्ञान संततेश्च शिवप्रदं। तदनन्तरं यत् महाज्ञानस्य संततिः प्रादुर्भवति येन शिवत्वं प्राप्यते स हि तत्रापरो भावः परभाव निमीलितः। स हि परमः भावः। ये परमः भावः किं? यत् महाज्ञानसन्ततेः शिवप्रदाया महाज्ञानसन्ततेः यत् प्रादुर्भावः स एव अत्र परभावः। स हि तत्र अपरो भावः परभावनिमीलितः। अपरः भावः अत्र पाठान्तरे सहि तन्नापरभावः, तत् अपरभावः न भवति, परभावस्य निमीलनं, परभावम् आच्छाद्य अपरभावः जी तद्भवति। परभावः तत्र भवति येन अपरभावः निमील्यते आच्छाद्यते असत् क्रियते। जी न्यग् भवति, न्यक्कारः भवति अपरभाव परभावस्य। परभावम् अन्यत्र अन्यभावः इति पदे इति विवक्षया। यतोहि अग्रे वैष्णवादीनां अत्र वैष्णवादिमतानाम् अत्र निरासः वर्तते। न तु रूढिमुपागच्छेत् अशुद्धाध्वविधाविव। यत् अशुद्ध अध्वसु यथा वैष्णवाः बौद्धाः ये बौद्धादि शासनान्तरनिष्ठ बौद्धाः भवन्ति मायाधः मायाप्रमातारः शून्यप्रमातारः। वैष्णवाः भवन्ति विद्यारागेण रञ्जिताः अधोदृष्टयः विद्या परिमिताः वैष्णवादयः भवन्ति। तेन वैष्णवबौद्धादि शासनान्तरनिश्चिता वैष्णवबौद्ध इत्यादीनाम् अत्र अन्येषामपि ग्रहणं भवति। अन्येषां न्यायवैशेषिक और सांख्य योगादीनां यथा सम्यग् न मुच्यन्ते न तथा वैष्णवा स्मृता एतेषां सम्यग् मोक्षः न भवति, तथा शैव संस्कृतानां सम्यग् मोक्षः भवति। कथं भवति? अतिमार्गक्रमकुलत्रिगस्रोतोऽन्तरादिषु। क्रमे ये कुलमार्गे स्थिताः त्रिकमार्गे स्थिताः अन्यस्रोते स्रोत पंचस्रोतांसि भवन्ति। पंचस्रोतांसि दश रौद्र यामलाः और अन्ये चतुष्षष्टि अष्टाष्ट एतेषां नाम स्रोतांसि। भवता तु अधीतं तंत्रसारे। जी तो ये येषु स्रोतांतरेषु ये स्थिताः त्रिक्रम कुल त्रिक इत्यादिषु ये स्थिताः ते सम्यग् मुच्यन्ते, अन्ये नहीं। जी अन्येषां ये बौद्धादयः शून्यदृष्टिपराः वैष्णवाः अधोदृष्टयः विद्यारागेण रञ्जिताः और बौद्धादयः ते बुद्धि नैयायिकाः बुद्धितत्त्वपरिमिताः सन्ति। तो सर्वे एतेषां मोक्षः तावत् न भवति यावत् इमे शैवमार्गे दीक्षिताः न भवन्ति। परमेशान शास्त्री तु ये सम्यक् दीक्षिता नराः तेषां नैवापवर्गस्य लाभे भेदोऽस्ति कश्चन। किंतु ये परमेशान शास्त्री आगम शास्त्री ये सम्यक् दीक्षिताः तेषाम् अपवर्गस्य लाभे कश्चित् भेदः नास्ति। अर्थात् ते
नूनं मुक्ताः भवन्ति न चैतदतिरिक्तोऽपि मोक्षोपायोऽस्ति कश्चन अन्येऽपि सन्ति वैष्णव यथा नृणामेको गम्यस्त्वयि किं वर्तते नृणामेको त्वमसि पयसामरणयोः तेषामपि जी परम्परया कश्चित् मोक्षोपायः भविष्यति कथयति न चैतदतिरिक्तोऽपि मोक्षोपायोऽस्ति कश्चन केवलं क्वाप्यनायासा जीवन्मुक्तिक्रमेण च तो जीवन अनायासः जीवन मुक्ति क्रमेण एव तत्रैव मोक्षोपाय अन्यत्र क्वापि मोक्षोपाय नास्ति शीघ्रमेव परा सिद्धिर् यथा अस्मद्दर्शनेषु यत्र शीघ्रमेव सिद्धिर्भवति चैत्यमानेषु देहादिषु अपि चिदात्मैक्य प्रतिपत्ति दार्ढ्यात् जीवन मुक्ति अतीव सरलम् एतत् जी शीघ्रमेव परा सिद्धिर्यथा अस्मद्दर्शनेषु क्वापि तत्त्वावली योग परिपाटी क्रमाच्चिरात् तैतै क्रियाकलापैश्च लभ्यते परमं फलम् अत्र मुमुक्षा एव न जायते ईश्वरानुग्रहादेव पुंसाम् अद्वैतवासना महदभय जी परित्राणात् द्वित्राणाम् उपजायते केषाञ्चिदेव भवति जी महदभय परित्राणात् द्वित्राणाम् उपजायते मोक्षस्य अन्यत्र केनापि उपायेन तत् तैतैः क्रियाकलापेश्च लभ्यते परमं फलम् अन्यत्र न भवति इति न ब्रूमः शीघ्रं न भवति शीघ्रमेव परा सिद्धिर्यस्मात् यथा अस्मद्दर्शनेषु इति क्वापि तत्त्वावली योग परिपाटी क्रमात् चिरात् तत्त्वावली योग तत्त्वानाम् अवली सरणी भवति केचन विद्यातत्त्वे केचन रागतत्त्वे केचन मायातत्त्वे पर्यवसिताः तो तेषां तत्त्वावली योगः ततः ऊर्ध्वं गत्वा क्रमात् चिरात् महता विलम्बेन तेषां भवति तत्त्वावली योग परिपाटी क्रमात् चिरात् भवति झटिति यथा शीघ्रमेव परा सिद्धिर्यदा अस्मद्दर्शनेष्वपि ये कृष्णन् महाभागाः सन्ति जी स्वामी नारायण ये मालिनी विजयवार्तिकम् अधीयते शताधिक पंचनवतितमः श्लोकः ग्रन्थः वर्तते भवतां सिस्टम् सिस्टम् मध्ये वर्तते तत्र शीघ्रमेव परा सिद्धिर्यथा अस्मद्दर्शनेषु इति तन्न भवति तैतै क्रियाकलापैश्च लभ्यन्ते परमं फलम् अत एवास्ति संहारदृशां कौलिक्यपीह दृक् यथोक्त कालपादादौ दीक्षयेत श्वपचानपि तदुन्मेषादिका पञ्च या पूर्वं प्रागभेदतः तैतैः क्रियाकलापैः परमं फलं लभ्यते अस्मिन् मार्गे आगमिक मार्गे अत एवास्ति संहारदृशां कौलिकी अपि इह दृक् यथा तत्र प्रोक्तम् आसीत् कौलिकीयं कौलिकोऽयं विधिर्देवी मम हृद्व्योम्न्यवस्थितां परात्रिशिका शास्त्रे तद्वत् इहापि अत एवास्ति संहारदृशां कौलिकी अपि इह दृक् यथोक्तं कालपादादौ दीक्षयेत् कालपादतन्त्रे आगमे लिखितं यत् श्वपचान् अपि येषामपि दीक्षा स्यात् तत्र वैष्णवेषु अपि मन्यते अहोतो स्वपचोतो अहो वत् स्वपचोतो वरीयान् यज्जिह्वाग्रे वर्तते नाम तुभ्यम् नामग्रहणादौ एतेषाम् अन्त्यजानां तदनन्तरं स्वपचानामपि अधिकारः विधीयते आगमे स्वपचान् इति अत्र पक्षे दीक्षयेत् स्वपचान् अपि इति पाठः समीचीनं प्रतीयते अन्यत्र अपि दीक्षयेत् एभ्यः दीक्षाया आदानम् अपि विधीयते लामसरायजी इदानीं न सन्ति तेभ्यः पृष्टमासीत् आपञ्चमान् दीक्षयेत् आपञ्चमान् पञ्चमाभ्यः पञ्चमः भवति स्वपचः येषामपि दीक्षां कुर्यात् तो तत्र दीक्षयेत् स्वपचान् इति स्वपचान् अपि इति पाठः श्लिष्टतरः भविष्यति
चिदुन्मेषादिका पंच या पूर्वं प्रागभेदतः प्रोक्ता परस्मिन् चिन्नाथे भैरवे समवायतः तायेव भाव तायेव भाव उपाध्यंश उपाधि लब्ध भेद विभाविता अंश लब्ध भेद श्वपचानपीति पक्षे यत् अन्यत्र श्रीविद्याक्रमे यत् प्रोक्तम् तत्र यत् प्रोक्तं श्वपचेभ्यो विगृह्णीयात् यदि भाग्येन लभ्यते श्वपचेभ्यो विगृह्णीयात् यदि भाग्येन लभ्यते तत्र विद्यायाः स्तुत्यर्थम् एतत् प्रोक्तम् श्वपचे अपि इत्यनेन किमुत कैमुतिकन्यायेन किमुत ब्राह्मणादिभ्यः येषां दीक्षादाने निसर्गतोऽप्यधिकारः विद्यते इहापि दीक्षयेत श्वपचान् इति दीक्षयेत श्वपचान् अपि इति पाठः समीचीनः चिदुन्मेषः अग्रे पठ्यते भवता ता एव भावोपाधि अंशलब्ध भेद विभाविता भेदांशमेव पुषणन्ति प्रागभेदजुषोप्यलम् तथा हि ओदन संभोगो यो देहस्योपचायकः कफसञ्चयपातेन स देहस्यापचायकः ननु देवस्य विश्वात्म भेदेपि स्वापरिच्युते विकारिषु एव योग्यानाम् उपाधीनां गतिः कुतः तदुपाधिवशाद् भेदो भैरवी भावसंज्ञा संभवात् इति नास्मन् मनोभूमा उपारोढुं विहार्हति तूष्णीं विकारिणिको भावाः सन्ति इति ह्यति साहसम् इति साहसम्। तो एतावता यत् प्रोक्तं यत् कल्पपादादिषु प्रोक्तः परस्मिन्नाथे भैरवे समवायत यतो हि सर्वं चिन्नाथे चिन्मये भैरवे समवायतः सर्वं तत्र सर्वमनुस्यूतं वर्तते ता एव भावोपाध्यंश लब्ध भेद विभाविता भावोपाधि अंशेन यत् भेद विभाविता यत् प्राप्तं ता एव भेदांशम् एव पुष्णन्ति तेषामपि अभेदे एव समर्पकत्वं भेदांशे प्रागभेदजुषोप्यलं प्रागभेदा यत् पुरा नाम शिशिक्षोन्मेषात् पूर्वं यत् अभेदम् आसीत् तम् एव भेदांशम् एव तत् पुष्णन्ति यथा हि ओदन संभोगो यो देहस्योपचायक ओदन संभोगः भक्त इत्यादिकं भक्तं भुक्त्वा शरीरं पुष्यते देहस्य उपचायक उपचीयते यदन्नेन तिरोहति यदन्नेन तिरोहति वेदेपि वर्तते वाक्यम् अन्नेन अतिरोहति एदन्नेन तिरोहति एतावानस्य महिमा अथोज्जायागिश्च पुरुषः अन्नेन ओदनेन ओदनादिभ्य ओदन संभोगः देहस्य उपचायक देहस्य वृद्धिर्भवति कफसञ्चयपातेन स देहस्यापचायकः तेनैव यदि कफादिसञ्चयः भवति ओदनेन तेनैव देहः कार्श्यताम् अपचयः देहस्य अपचयः भवति ननु देवस्य विश्वात्म भेदेपि स्वपरिच्युतेः विकारिषु एव योग्यानाम् उपाधीनां गतिः कुतः ननु तो ये यत् प्रोक्तं भेदांशम् एव पुष्णन्ति प्रागभेदजुषाः यत् आसीत् अभेदजुषाः शिशिक्षोन्मेषात् पूर्वं तत् शिशिक्षायाः अनन्तरं भेदांशं पुष्णन्ति तस्य उदाहरणं प्रस्तूयते ओदन संभोगः ओदनादि भक्षणं यथा देहस्य उपचायकः देहस्य वृद्ध्यर्थं भवति वृद्धिहेतुर्भवति स एव ओदन संभोगः कफ आदि संचयेन देहस्य अपचायकः भवति। अत्र विषमा अस्मिन् दृष्टान्ते दार्ष्टान्ते वैषम्यम् उपस्थापितं ननु देवस्य विश्वात्मभेदेपि स्वापरिच्युते विकारिषु एव योग्यानाम् उपाधीनां गतिः कुतः किन्तु विश्वात्मभेदेपि स्व अपरिच्युते यावत् तस्य स्वमहिमातः परिच्यवः न भवति देवस्य ये तत् किं क्रमसर्ग इत्यादि विधौ
अपचय परिच्युतिः यावत् न भवति तस्य देवस्य विश्वात्मभेदे सति अपि विकारिषु एव योग्यानाम् उपाधि विकारिषु योग्यानाम् उपाधीनां गतिः कुतः अर्थात् न कुतोपि तदुपाधिवशात् भेदो भैरवी भाव संभव भैरवी भैरव चिन्नाथे चिद परस्मिन् परभैरवी चिन्नाथे चिन्मयी भैरवी तत्र सद्वितीयत्वाभावात् तदुपाधिवशात् वशाद भेदो भैरवी भाव संभवात् तदुपाधिवशात् योग्यानां विकारिषु एव योग्यानाम् उपाधीनां विकारिषु एव उपाधय विकारिषु एव युज्यन्ते। तो अस्मिन् देवस्य विश्वात्मभेदे स्वपरिच्युते स्वमहिम्नि अवस्थिते भेदे उपाधीनां गतिः कुतः न कुतोपि इत्यर्थः। उपाधिवशात् भेदो भैरवी भाव संभवः इति नास्मन् मनोभूमां भूमौ उपारूढुम् इहार्हति। तो यद् भवता प्रोक्तम् उपाधिवशात् भेदः भैरवे भावसंभवः भावानां संभवः भवति उपाधिवशात् तत् अस्माकं मनोभूमौ उपारोढुं नार्हति। तत् अस्माकं भवतां सिद्धान्तः न रोचते। तूष्णीं विकारिणो भावाः सन्ति इति यतिसाहसम्। विकारिणः भावाः तूष्णीं विकारिणो भावाः तूष्णीं सन्ति इति वक्तुं साहसम् एव। अग्रे देवः स एव विश्वात्मा स एव विश्वात्मा देवस्य विश्वात्मा तथा रूपेण भासते अनुपाधेरभिन्नस्य भिन्नं नोपाधिभासनम् नन्विद्धं तद सत्यं स्यात् कथं सत्यं तदेव हि तथावभासादन्यत्व किम् असत्यं निरूप्यताम्। किं सत्यं निरूप्यताम्। देव स एव देवः विश्वात्मा तथा रूपेण विश्वरूपेण भासते। अनुपाधेरभिन्नस्य भिन्नं नोपाधिभासनं। यः अनुपाधिः निरुपाधिः अभिन्नः वस्तुतः यस्मिन् भेदः नास्ति भिन्नं नोपाधिभासनं तस्मिन् यत् उपाधिना यत् तस्य भिन्नतया भासनं भवति तद् वस्तुतः तस्य उपाधिभासनं भिन्नं न भवति। ननु इत्थं तदसत्यं स्यात् कथं सत्यं तदेव हि। ननु इत्थं यदि इत्थं नाम यदि अनुपाधेरभिन्ने यदि उपाधीनां भासनं भिन्नतया उपाधीनां भासनं स्यात् चेत् यदि एतत् सत्यं तत् कथं सत्यं तदेव हि तदेव सत्यं कथं तथावभासनात् अन्यत् क्व किं सत्यं निरूपताम्। तो यदानीं भासनात् उपाधीनां भासनं न भवति तस्मिन् दशायां किं सत्यं भवति तद् निरूप्यताम्। तो ननु एवं स्वप्नसंसारः किं सत्यं किं त्वसौ किल अभीष्टार्थक्रियान्वन्ध्यो सत्यो व्यवहृतः परम् एतच्चाग्रे प्रपंचेन युक्तियुक्तं निरूप्यते तस्मात् उन्मेषशक्तिर्या पूर्वमासीत भेदिनी। ननु एवं स्वप्नसंसारः किं सत्यं किं त्वसौ किल। ननु स्वप्नसंसार एवं स्वप्नसंसारः किं सत्यं किं त्वसौ किल अभीष्टार्थक्रियावन्ध्योऽथ सत्यो व्यवहृतः परम् एतच्चाग्रे प्रपंचेन युक्तियुक्तं निरूप्यते तदुन्मेषशक्तिभ्यां पूर्वमासीत् अभेदिनी। ये स्वप्नसंसारः सत्यं वा किन्तु असौ सत्यं किं सत्यं किं तु असौ किल। स्वप्नसंसारः पृच्छ्यते किं सत्यं किन्तु असौ सत्यमेव। अभीष्टार्थक्रियावन्ध्यो असत्यो विवरतः परम्। असत्यः किं नाम असत्यत्वम् अभीष्टार्थक्रियावन्ध्यत्वम् व्यवहृतः परम् एतच्चाग्रे प्रपंचेन युक्तियुक्तं निरूप्यते तस्माद् उन्मेषशक्तिर्या पूर्वमासीदभेदिनी भावोन्मेष स्वरूपासौ याता तत्पुरुषस्थितिः तदभिन्नं यदग्राह्यं यच्चा ग्राहकमीश्वरम् इति श्वः इतः अग्रे श्वः ध्येष्यामः। ओम
श्रीनाथादिगुरुत्रयं गणपतिं पीठत्रयं भैरवं सिद्धौघं बटुकत्रयं पदयुगं दूतीक्रमं मण्डलं वीरान् द्व्यष्टचतुष्कषष्टिनवकं वीरावली पंचकं श्रीमन्मालिनी मंत्रराजसहितं वन्दे गुरुर्मण्डलम्। प्रणमामि। ओम नमो अहमर्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने। अस्य विषयः निरूपितम् आसीत्। विषयः एतावता निरूपितं, सन्देहः अपि निरूपितम्। अधिकरणं भवति विषयो विषयश्चैव पक्षौ पूर्व परौ तथा निर्णयश्च पंचांगम अधिकरणस्य पंचांगम भवति। पंचांगम अधिकरणं तो विषयः प्रोक्तं, विषयः मीमांसितं, ब्रह्मविचारार्हं भवति न वा इति इदानीं विषयः स गुरुमेवाभिगच्छेत्, अपरा आसीत् तद्विज्ञानार्थं गुरुमेवाभिगच्छेत् और नास्ति कृतेन परीक्षलोकान् कर्मचितान् ब्राह्मणो निर्वेदमायात्। तो इति द्वाभ्यां विषयः निरूपितम्। इदानीं संदेहः अपि यस्य संदेहस्य विचारः जातः, ब्रह्मविचारयोग्यः न भवति भवति वा इत्यस्य विचारः अभूत्। इदानीं ततो ब्रह्मविषयं ज्ञानम् अपि न सम्भवति। तो ब्रह्मविषयं ज्ञानं तदनन्तरं फलम् मुक्तिः प्रयोजनम् अनादिसिद्धसंसारस्य दुरुपहनवत्वात् इत्येवं प्राप्ते ब्रूमः। वादी यदि कथयति मुक्तिः अपि प्रयोजनं नास्ति, ब्रह्मविषयं ज्ञानं न भवति, कथं न भवति, तथा प्रयोजनं च न किञ्चित् पश्यामः। ब्रह्मज्ञानस्य कश्चित् प्रयोजनम् अपि नास्ति, मुक्तिः अपि प्रयोजनम् इति स्यात् चेत् तच्च नास्ति ब्रह्मज्ञानस्य ब्रह्मविचारस्य वा। वादी एवम् आशङ्कते। अनादिसिद्धसंसारस्य दुरपहनवत्वाद् इत्येवं प्राप्ते ब्रूमः सर्वदा समारम्भणीयं शास्त्रम्। तो संदेहात् संदिग्धतया विषयत्व संभवात्। अत्र संभवः संदेहस्य अपि यः विचारः जातः। संदेहः नाम यति गुरुपसदन श्रुतिः गुरुपसदनेन अपि तद्ज्ञानं सम्पादयति इत्येवम् आदरातिशय प्रकटनार्थो विधिस्वरूपार्थवादः। विधिस्वरूपनाम अत्र अर्थवादः आदरप्रकटनार्थं भवति। अटेत् पृथ्वीं कृष्णां सशैलवन काननां यदि लभ्येत पितर्येषु साम्नाम् अक्षरचिन्तकः। अत्र साम्नाम् अक्षरचिन्तकः, सामसु अक्षरमुद्गीतम् उपासीत छन्दोगे वर्तते न वा। अत्रापि एक अनुवाकः वर्तते, सर्वेखां वा एक वेदानागुं साम यत् सर्वे खामैव तद् वेदानागुं रसो यत् साम। किं वर्तते दिवाकर जी? रुद्र्यां सर्वान्ते मंत्र आगच्छति। सर्वेखां वा एक वेदानागुं रसो यत् साम सर्वेखामैव तद् वेदानागुं रसो यत् साम। तो एवं यः सामसु साम्नाम् अक्षरचिन्तकः पितृयेषु साम्नाम् अक्षरचिन्तकः यदि कश्चित् स्यात्, तस्य दर्शनार्थं तस्य सेवार्थम् अटेत् पृथिवीं कृत्स्नां सशैलवनकाननं यदि लभ्येत पितृयेषु साम्नाम् अक्षरचिन्तकः इति वदति। तो अत्र साम्नाम् अक्षरचिन्तकः पितृयेषु साम्नाम् अक्षरचिन्तकस्य महात्म्य अस्य अतिशय आदर प्रकटनार्थं विधिस्वरूपार्थवादः वर्तते। सहि यदि एकं भोजयेत् श्राद्धे छन्दोगं तत्र भोजयेत्। ये श्राद्ध भोजने श्राद्धादौ विधिर्वर्तते। दशावरान् भोजयेत्, नैगं भोजयेत्। भवतः श्राद्धे कति ब्राह्मणाः निमन्त्र्यन्ते भोज्यन्ते? द्विब्राह्मणाः। न्यूनतमाः द्वौ ब्राह्मणौ आमन्त्र्येते।
तो यदि एकं भोजयेत् श्राद्धे, यदि ते सर्वेषाम् अलाभे एक एव यदि भोजनीयः एकस्मै सब यदि एकं भोजयेत् श्राद्धे छन्दोगं तत्र भोजयेत्। छन्दोग सामवेदे छन्दोग शाखाध्यायी छन्दोगाः किं भवन्ति? सामसारः ताण्ड्यशाखीयः ताण्ड्यशाखीयः ब्राह्मणः भोजयेत्, ब्राह्मणं भोजयेत्। सामवेदः तत्र वर्तते। सामवेदिनः यदि यदि आगतः तत्र श्राद्धमेव निराशा पितरं गतः गता इति वर्तते तत्र। निराशा पितरं गतः। ये प्रति येन स्वकीय श्राद्ध पद्धति इत्यस्मिन् स्वयं प्रक्षिप्तम्। क्वचित् ऊर्ध्वपुण्ड्रधारिणं दृष्ट्वा निराशाः पितरः गतः, क्वचित् त्रिपुण्ड्रधारिणं वीक्ष्य निराशा पितरः सामवेदिनं दृष्ट्वा सद्यः श्राद्धं समाप्य। यदि एकं भोजयेत् श्राद्धे छन्दोगं तत्र भोजयेत्, अर्थात अन्य शाखीयं न भोजयेत्। ऋचो यजुंश्च सामानि तृतीयं तत्र विद्यते। छन्दोगे रचद्यूढः साम गीयते। ये सामवेदिनः ते बहु किं ऋग्वेदम् अपि जानन्ति, यजुर्वेदम् अपि जानन्ति, सामवेदं तु जानन्ति एव। तो एवं तृतीयं तत्र विद्यते इति विधिपरिगृहीत छन्दोग प्रशंसार्थो विधिस्वरूपो अर्थवा। अत्र विधिस्वरूप अर्थवादः, ये विधिवत् प्रतीयते अर्थवादः, विधिवत् अर्थवादः प्रतीयते, किन्तु विधिः नास्ति, अर्थवाद एव। न तु गुरूपसदनश्रुतिर्विधिः। तत्र वादी कथयति तद्वत् गुरूपसदनश्रुतिः विधिर्नास्ति। तद्विज्ञानार्थं किमस्ति? गुरुमेवाभिगच्छेत्। तद्विज्ञानार्थं स गुरुमेवाभिगच्छेत्। अयत्नलभ्ये तदनुभवे साधनविधानान् अपेक्षणात् न च ब्रह्मानुभवार्थं साधनविधानानि अन्यथा अनुभवत्येव ब्रह्मजीवात् अन्यदिति कल्पनीयम्। तो न तो गुरूपसदनश्रुतिर्विधिः, गुरूपसदनश्रुतिः विधिः नास्ति, तद्वद् विस्वरूपार्थवादः। अयत्नलभ्ये तदनुभवे भूतं ब्रह्म, तस्य कृते कश्चित् मनोव्यापारादि न अपेक्षते। साधनविधानान् अपेक्षात् तस्य कृते कश्चित् साधनम् अपि न अपेक्षते। न च ब्रह्मानुभवार्थं साधनविधानानि अन्यथा अनुपत्त्येव ब्रह्मजीवाद अन्यदिति कल्पनीयम्। तो यदि ब्रह्मानुभवार्थं साधनविधान व्यतिरिक्तम् अन्यत् किमपि नास्ति, अन्यथा अनुपत्तिः, यस्य कृते स्वभाव प्रयोज्य उपपाद्य अभाव प्रयोज्य उपाद्य अभाव प्रयोज्य उपाद्याभावः उपपाद्यकाभावः उपपादकाभाव प्रयोज्य उपपादकाभावः भवति। अन्यथानुपपत्तिः। अन्यथानुपपत्त्या एव ब्रह्मजीवादन्यत् इत्यपि न कल्पनीयम्। अवान्तरवाक्यार्थ स्वारस्यानुरोधेन महातात्पर्यविषयार्थ भंगा योगात्। अन्यथा हि को हि तद्वेद यद्यमुष्मिन् लोको अस्ति न वा इति वाक्यार्थ स्वारस्यानुरोधेन ज्योतिष्टोमेन स्वर्गकामो यजेत इति प्रधानवाक्यार्थ परित्याग प्रसंगात् इत्याशयेन पूर्वपक्षम् उपसंहृत्य सिद्धान्तं प्रति जानीते इति प्राप्ते ब्रूमः। तो एतावता वादिभिः नानाविधाया शंकाः क्रियते, तां प्राप्ते इति प्राप्ते ब्रूमः सर्वथा समारंभणीयं शास्त्रम्। अग्रे पठ्यताम्। मम पार्श्वे ग्रन्थः वर्तते, किञ्चित् बाधा वर्तते। संदिग्धत्वं तावत् उपपादयति यदयम् इति। असंदेहः पादिन्याः श्रुतेः कथं संदेह हेतुत्वम् इति चेत् तत्राह निरस्त। अस्य संक्षेपेण ह्यः अस्माभिः विचारितम् आसीत्, इदानीं किञ्चित् संक्षिप्य अस्य पुनरावृत्तिः क्रियते सिंहावलोकनन्यायेन।
निष्कलं निष्क्रियं शांतं निरवध्यं निरंजनं यः काल कालो गुणी सर्वविद्यः इत्यादि श्रुतिभिश्चावगम्यताम्। तत्र संदेह हेतुत्वम्। तो संदेह हेतुः श्रुतिवाक्येषु संदेहः न शक्यते कल्पयितुम्। अनादिकाल प्रवृत्त देहात्म भ्रमादि वासना मूल नानाविध कर्म फल भोगानुगुण मनुष्य पशु पक्षी सरीसृप तरुगुलमलतादि शरीर प्रवेश निर्गम व्यापार परवशः तत्प्रयुक्त निरवधिक दुख भोक्ता च जीव इति वैराग्यापाद उदाहरणिष्यमाण श्रुति प्रत्यक्षानो भवैश्च अवगतम्। किम अवगतम्? ये असंदेहापादिन्य ब्रह्म शब्दस्य किमासीत् असंदेहापादिन्या श्रुतिः कथं संदेहहेतुत्वम् इति चेत् तत्राह असंदेहापादिन्या श्रुतिः संदेहापादकत्वं कथम् इति अस्य समाधानं क्रियते। वैराग्य जीव इति सुख दुख भोक्ता जीवति जीवस्य ब्रह्मणः ब्रह्म यदि वा ततो अन्यत् सर्वत्रापि यदि जीव एव ब्रह्म यदि वा ततो अन्यत् सर्वथापि शास्त्रारंभे न क्वचित् अनुपपत्तिः। प्रथमे पक्षे यदि जीवः ब्रह्म तर्हि अपि शास्त्रारंभे अनुपपत्तिः नास्ति। यदि जीवः ब्रह्मणा अभिन्नः तर्हि अपि शास्त्रारंभे अनुपपत्तिः नास्ति। अर्थात् सर्वथा समारंभणीयं शास्त्रम्। अनादिकाल प्रवृत्त देहात्म भ्रमादिवासना अत्रापि जीव इति वैराग्यापादोदाहरिष्यमाण इति श्रुति प्रत्यक्षानुवैभवश्च अवगतम्। ततो विरुद्ध धर्मादिकरणत्वात् भाव्यं ब्रह्मणा जीवादन्येन ततश्च केनाभिप्रायेण जीव ब्रह्मणोः समानाधिकरण्य निर्देश इति तद्गतिर्वक्तव्या। तो यदि केनाभिप्रायेण जीव ब्रह्मणोः समानाधिकरण्यं यत् प्रोक्तं तत् कथं सिद्ध्यति इत्यपि वक्तव्यम्। अन्यथा गत्यन्तराभावे विरुद्ध धर्माधिकरणत्वेपि श्रुतिबलात् ब्रह्मणः प्रसिद्ध जीवरूपता एव सिद्ध्येत। यदि अन्यः कश्चित् गतिः नास्ति यया समानाधिकरण्य निर्देशः भवति सा गतिः वक्तव्या। यदि नास्ति सा गतिः सा युक्तिः नास्ति तर्हि विरुद्ध धर्माधिकरणत्वेपि श्रुतिबलात् ब्रह्मणः प्रसिद्ध जीवरूपता एव सिद्ध्येत। असंगत्वादि श्रुति सिद्धं जीवस्य शुद्धं रूपमस्ति तदेव तात्विकम् इति तद्रूपतः वा सिद्ध्येत इति तद्गति विचार प्रयोजकं संदेहमेव अयमात्मा ब्रह्म इत्यादि श्रुतयः प्रयोजयन्ति। स्पष्टं जातम्? असंगत्वादि असंगो ह्ययं पुरुषः इत्यादि या श्रुतिसिद्धं जीवस्य शुद्धं रूपं तदेव तात्विकम् इति तद्रूपतः वा सिद्ध्येत इति तद्गति विचार प्रयोजकं संदेहमेव अयमात्मा ब्रह्म इत्यादि श्रुतयः प्रयोजयन्ति। न तु जीव एव ब्रह्म इति निश्चयं जनयन्ति इत्यर्थः। एतयोरित्यस्य ब्रह्मजीवत्वपरत्वे एकभावः एकत्र धर्मिणि एकत्र धर्मिणि सद्भावः जीव ब्रह्मपरत्वे तु ऐक्यम्। एकत्र धर्मिणि सद्भावः जीव ब्रह्मपरत्वे तु ऐक्यम्। अस्य अयमात्मा ब्रह्म इति श्रुतेः संदेहजनकत्वम् अत्र निरस्यते। एतयोः इत्यस्य ब्रह्मजीवत्वपरत्वे एकभावः एकत्र धर्मिणि सद्भावः जीव ब्रह्मपरत्वे तु ऐक्यम्। यदि ऐक्यं तर्हि एव भविष्यति यदि जीवः ब्रह्म एव। अत्र वादिना आशंक्यते पूर्ववृत्तधर्ममीमांसा शास्त्रविचारलब्धसंख्या मुष्ट्यधिकरणादि न्यायात्। ये तत्र तण्डुलमुष्टिः इत्यादीनाम् अष्टौ वा कस्मिंश्चित् यागविशेषे तण्डुलसंख्यां मुष्ट्यधिकरणादि न्यायात् अनुसन्धानवतः चरमश्रुत ब्रह्मशब्दार्था परिग्रहेण जीवे ब्रह्मशब्दस्य मरुत्वतीन्द्रशब्दस्येव संकुचितकृत्या जीव एव वेदान्तेषु मुमुक्षुवैदित्वाभिमतस्य ब्रह्मशब्दार्थ इति निश्चेतुं शक्यम् इत्याशङ्क्य विनिगमनाविरहेण तथा निश्चयासंभवार्थं विधान्तरेणापि
संशयप्रयोजकानि वाक्यानि उदाहरन्ति अपि चेति। अस्य शङ्का स्पष्टं जातं। शङ्का भवति पूर्ववृत्तधर्ममीमांसाशास्त्रे विचारलब्धसङ्ख्यामुष्ट्यादिकरणादिन्यायानुसन्धानवतः संख्यामुष्ट्यादिकरणे यत् कति मुष्टयः सन्ति एकस्मिन् यागे कस्मिंश्चित् यागे 8 कस्मिंश्चित् 4 कस्मिंश्चित् 9 मुष्टिकाः परिमितं तण्डुलं यद्वा व्रीहयः तण्डुलं पृथक् स्थाप्यते क्व च वा क्व प्रस्थाप्यते तस्य अनुसन्धानं येन सम्यक् कृतं अनुसन्धानवतः चरमश्रुतब्रह्मशब्दार्थपरिग्रहेण जीवे चरमश्रुत सर्वान्ते कस्मिंश्चित् यागे 1 कस्मिंश्चित् 4 कस्मिंश्चित् 9 मुष्टयः सर्वान्ते 9 मुष्टयः चरमश्रुत ब्रह्मशब्दार्थपरिग्रहेण जीवे ब्रह्मशब्दस्य मरुत्वतीन्द्रशब्दस्य इव संकुचितवृत्त्या ब्रह्मशब्दस्य मरुत्व इंद्र इत्यादि शब्दस्य एव संकुचितवृत्त्या जीव एव वेदान्तेषु मुमुक्षुवेद्यत्वाभिमतस्य ब्रह्मशब्दार्थ इति निश्चयितुं शक्यं इत्याशङ्क्य। जीव एव संकुचितवृत्त्या ब्रह्म एव जीवः निश्चेतुं शक्यम् इत्याशङ्क्य विनिगमनाविरहेण अनिश्चयासं तत्र विनिगमः अत्र न भवति। विनिगमः न्याय पञ्चावयवेषु विनिगम तथा निश्चयासंभवार्थं विधान्तरेणापि संशयप्रयोजकादिवाक्यानि उदाहरति अपि चेति ननु षड्विधतात्पर्यलिङ्गोपेतत्वात् तत्त्वमसि अहं ब्रह्मास्मि एवमात्मा ब्रह्म विज्ञानं ब्रह्म इत्यादि श्रुतयः एव तात्विका भेदपरा न तु अन्नादिश्रुतयो नवाजीव ब्रह्म भेदश्रुतयः इति चेत् तर्हि प्रतिवेदान्तम् उपक्रमोपसंहाराभिस्तात्पर्यनिर्णयो महता विचारेण साध्य इति तदर्थं विचारित शास्त्रमारम्भणीयम् एव स्यात्। तदर्थं विचारशास्त्रमारम्भणीयम् एव स्यात्। तत्र प्रथमस्तु अन्नमयादिषु यत् ब्रह्म प्रोक्तम् अन्नं ब्रह्मेति मनो ब्रह्मेति व्यजानात् विज्ञानं ब्रह्मेति विजानात्। तत्र ब्रह्म इत्यस्य ब्रह्मणः तत्र नानात्वं नाभिप्रेतम्। अन्नादिश्रुतयो नवाजीव ब्रह्मभेदश्रुतयः तत्र ब्रह्मणः नानात्वे सति तत्र ब्रह्म इति स्थाने जीव इति कदाचित् कश्चित् जानीयात् श्रुतयति चेत् तर्हि प्रतिवेदान्तं प्रति उपनिषत्सु एकैकस्मिन् उपनिषदि प्रतिवेदान्तम् उपक्रमोपसंहारादिभिः षड्लिङ्गेन यद्वा तात्पर्यनिर्णयः महता विचारेण साध्य इति तदर्थं विचारशास्त्रम् आरम्भणीयम् एव स्यात्। यदि षड्विधतात्पर्यलिङ्गोपेतानि तत्त्वमस्यादिवाक्यानि जीवब्रह्मणो स्वरूपा वेदपराणि इति सिद्धान्ती मन्येत तदा प्रत्यक्षसिद्धो जीव एव ब्रह्म तव मतं चेत् प्रत्यक्षसिद्धस्य तस्य न शास्त्रविषयतया जीवस्य शुद्धं निर्विशेषम् अप्रसिद्धं रूपान्तरं ब्रह्म इति तव मतं चेत् तस्य अत्यन्त अप्रसिद्धस्य बुद्ध्यारोहा अनर्हस्य न शास्त्रविषयता इति पूर्वपक्षिणा ब्रह्मणो विषयत्वा संभवे समर्थ्यमाने सिद्धान्तिनः कुतो हेतुर्जीव एव ब्रह्म येन तस्य विषयत्वं न संभवेदिति हेत्वाकाङ्क्षा न भवति। सिद्धान्तिना उच्यमानस्येव जीवो ब्रह्म इत्यर्थस्य पूर्वपक्षिणा अनुदितत्वात् इति तत्र पूर्वपक्षिणा स्वानुदित अर्थोपपादनार्थं तदनुकूलन्यायविचाराय शास्त्रारम्भो नापेक्ष्येत। इति शास्त्रारम्भः पूर्वपक्षे नेट
श्री राम।